ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अग्रिम श्लोकः श्लोकद्वयमपि अग्नेः एव। आम्। अग्नेः नामानि रोहिताश्वो वायुसखः शिखावानाशुषुक्षणिः हिरण्यरेताहुतभुक् दहनो हव्यवाहनः। पदच्छेदं कर्तुं शक्यते वा? आम् महोदय। हम्म, रो रो रोहित रोहिताः न न रोहितस्वो रो रोहिताः रोहित रोहितस्वः वायुसुखः हम्म, शिखा शिखावानासु शिखावान् शिखावान् आसु शुक्षणी हिरण्य हिरण्यः एता उत उत भुक् उत भुक् दहनः हव्यवाहन हम्म, सम्यक् सर्वे सम्यक् नास्ति। चिन्ता नास्ति। रोहिताश्वः वायुसखः शिखावान् आशुशुक्षणिः हिरण्यरेता हुतभुक् दहनः हव्यवाहनः। ओ हम by chance did correct only, huh? अत्र सन्धिः अस्ति वा? आम् महोदय। अत्र प्रथम विसर्गस्य उकारादेश रोहितस्व तत्र अस्ति। अनन्तरं शिखावान् आशुक्षणिः रोहितस्वः अनन्तरं हिरण्य हिरण्य न न हुतु दहनो दहनः विसर्गस्य उकार आदेशः अस्ति। तत् दट्स् आल्। अत्र रोहिताश्वः पुल्लिङ्गशब्दः। रोहितः अश्वः यस्य इत्युक्ते तत्र लोहिताख्यः मृगः अश्वः अस्य अस्ति इति वा इति वक्तुं शक्यते, अथवा अश्व इव गतिसाधनं यस्य। तत्र रलयोरभेदः इति पाणिनीय सूत्रमस्ति किल, सूत्रं वार्तिकम्। रोहिताश्वः लोहिताश्वः एव अश्व इव गतिसाधनं यस्य इत्यर्थः। तत्र मेदिनीग्रन्थः किं वदति? रोहिताश्वश्चित्रभानौ हरिश्चन्द्र नृपात्मजे। तत्र रोहिताश्वः इत्युक्ते चित्रभानौ इत्युक्ते अग्नेः नाम एव, अथवा हरिश्चन्द्र नृपस्य पुत्रः इति नृपात्मजः। सः आम् सत्यवाक् सत्यपरिपालकः आसीत् किल आम् हरिश्चन्द्र। आम् तस्य पुत्रः अपि रोहिताश्वः। चित्रभानुः इत्युक्ते अग्निः एव, अग्नेः अपरनाम। तत्र वरुणस्त्वसितानश्वान् कुबेरः कुमुदोपमान् हुताशनः किंशुकान् भावायुर् भावायुः बभ्रूं तथा वृणोत् इति शालिहोत्र वदति इति दत्तमस्ति। तत्र वरुणः तु असितान् अश्वान् कुबेरः कुमुदोपमान् हुताशनः
किंशुकान् भावायुः बभ्रूं तथा आवृणोत् इति दत्तमस्ति। तस्य विवरणं न लब्धं मया, तत्तु द्रष्टव्यमस्ति। अग्रिमपदमस्ति वायुसखः। महोदय, चित्रभानुः तत्र तत् अत्र आगमिष्यति वा न आगमिष्यति? Separately in these slokas, will that also come again somewhere? चित्रभानुः आगच्छति, अग्रिमश्लोके अस्ति। अस्तु अस्तु। वायुसखः, अत्र वायोः सखः, तत्र समाने ख्यः स च उदात्तः इति उणादिसूत्रमस्ति। समानं ख्यायते जनैः इति सखा। तत्र राजाः सखिभ्यश्टच् इति समाससूत्रमस्ति किल। वायुसखा इत्युक्ते वायोः मित्रं। तदेव। आम् आम्। अत्र किं भवति, तत्र राजन् अहन् सखी शब्दानां तत्र अन्ते टच् प्रत्ययः आगच्छति, तदा तत्पुरुषसमासः भवति इति। वायुः सखा अस्य इति वा। अत्र अनंसौ इति सूत्रमस्ति। तत्र सखी शब्दः अस्ति किल, तस्य इकारस्य स्थाने इति आदेशः भवति। तदनन्तरं सु औजस् इति प्रत्ययाः विधीयन्ते। तदा सखा, सखायौ, सखायः एवं रूपाणि भवन्ति। शिखावान्, तत्र शिखावत् इति भवति। शिखा ज्वाला अस्ति अस्य, तदस्यास्त्यस्मिन् इति मतुप् प्रत्ययः, तद्धितप्रत्ययः। तत्र अन्यत् सूत्रमस्ति व्रीह्यादिभ्यश्च। तत्र मतुप् अर्थे किम् आगच्छति, इनि ठन्, इनि ठनौ इति सूत्रमस्ति, तत् अत्र न दत्तं। व्रीहि इत्यादि शब्दानाम् अनन्तरं तत्र इनि ठन्, इनि अथवा ठन् अपि प्रत्ययौ आगन्तुं शक्यन्ते। मतुप् अपि आगच्छति इति। तत्र पतञ्जलिमहर्षिः किं वदति, शिखादि, तत्र इनि इति शिखा, मेखला, संज्ञा, बलाका, माला, वीणा, वडवा, अष्टका, पताका, कर्मन्, चर्मन्, हंसा इत्यादिषु तत्र इनि भवति इति पतञ्जलिमहर्षिः वदति। शिखी, अत्र तप्रत्ययः नास्ति। शिखावत्, it is not ta pratyaya, sorry, twa, it is not, what I say, tavatu, it is not tavatu pratyaya, right? न तवतु नास्ति तत्र। Okay. It looks like exactly same, शिखावत्। अत्र शिखी वह्नौ बलीवर्दे शरे केतुग्रहे द्रुमे मयूरे कुक्कुटे पुंसि शिखावत्यन्यलिङ्गकः इति वदन्ति। शिखी इत्युक्ते वह्नौ इत्युक्ते अग्नौ, अग्नेः अपरं नाम। बलीवर्दः इत्युक्ते बुल् इति वदन्ति किल। शरस्य नाम अस्ति। केतुग्रहे, द्रुमे वृक्षः, कश्चन वृक्षः, मयूरे मयूरः, कुक्कुटः, पुंसि शिखावति, शिखावत्यन्यलिङ्गकः, शिखावति अन्यलिङ्गकः। सर इत्युक्ते बाणं।
हम्म। तो ओके, अग्रे शिखावत् आ, अन्य अन्य अर्थः, आ, अन्य अर्थः। हम्म। तदनन्तरम् आशुषुक्षणिः इत्यस्ति। तत्र आसमन्तात् शोष्टुमिच्छति अथवा आशु शोषयितुम् इच्छति इति। तत्र क्षणुहिंसायां तनादिगणीयधातुः उभयपदी अस्ति अथवा आङ् उपसर्गपूर्वक शुष शोषणे दिवादि तत्र परस्मैपदी भवति। उणादिसूत्रमस्ति आङ्गी शुषेः सनश्छन्दसि इति सूत्रेण अनि इति प्रत्ययम् आगच्छति। आशुषुक्षणिः अग्निः वातश्च इति अर्थः तत्र। आशु शीघ्रं, शु क्षणोति, आशौष्टुम् इच्छति इति। अग्रिमपदमस्ति हिरण्यरेताः, हिरण्यरेतस् इति सकारान्तपुल्लिङ्गः। तत्र हिरण्यं रेतो यस्य। हिरण्यरेताः पुंसि स्यात् दिवाकर हविर्भुजोः। तत्र पुल्लिङ्गे किं भवति? हिरण्यरेताः इत्युक्ते दिवाकरः इत्युक्ते सूर्यः, हविर्भुजः इत्युक्ते अग्निः। तो हुतभु हिरण्यरेतस् इत्युक्ते सूर्य अपि अस्ति। हा हम्म। हुतभुक् तत्र हुतं मन्त्रेण प्रक्षिप्तं घृतादि भुङ्क्ते। अन्येभ्योऽपि दृश्यते इति सूत्रमस्ति। तेन सूत्रेण क्विप् प्रत्ययः आगच्छति। तत्र भुजपालनाभ्यवहारयोः इति रुधादिगणीयधातुः परस्मैपदी। तत्र किं भवति? पालनाभ्यवहारयोः तत्र तादृश व्यवहारः अस्ति अस्य इत्युक्ते भुङ्क्ते, हुतं भुङ्क्ते, मन्त्रेण प्रक्षिप्तं घृतादि भुङ्क्ते इति। हुत इत्युक्ते किं महोदय? हुतम् आहुति ओ ओके ओके। आहुतिं हवन होम in yajnadi karyas they offer ahutim, that is यः हुतः खादति सः हुतभुक्। दहनः अत्र दहति इति दहनः। दह भस्मीकरणे भ्वादिगणीय धातुः नन्दिग्रहिपचादिभ्यः ल्युणिन्यचः इति सूत्रेण ल्युः इति प्रत्ययः आगच्छति। तत्र दहनः चित्रके भल्लातके अग्नौ दुष्टचेष्टिते इति मेदिनी ग्रन्थः वदति। दह भावे तत्र भावार्थे ल्युट् च इति सूत्रं तत्र ल्युट् इति प्रत्ययः आगच्छति अथवा ल्युः। इट् केन् बि ल्युः इन् भावार्थ इट् विल् बि ल्युट्। शोभनं जल्पनं शयनम् एतादृश। ल्युट् I am aware of. So ल्युः also another pratyay is there? Okay. अवगतं वा? ल्युः तो this nandigrahi pachadibhyah this has appeared in so many places in our previous sessions also. You can go to those slides and have a look at it. That's why I didn't add that explanation here. अस्तु महोदय। हव्यवाहनः अत्र हव्ये हव्यविषये वाहते यतते वाहृप्रयत्ने इति धातुः। तत्र भ्वादिगणीय धातुः आत्मनेपदी अस्ति। तत्र वह तस्य णिच्
प्रत्ययः आगच्छति, पुनः ल्युः आगच्छति नन्दिग्रहीपचादिभ्यः। हव्यं वहति इति हव्यवाहनः। वह प्रापणे, तत्रापि भ्वादिगणीयधातुः उभयपदी अस्ति। णिच् प्रत्ययः तत्र एतदेव So, नन्दिग्रहीपच। हा, अत्र हव्य हव् हव्य हव्य इत्युक्ते किं महोदय? that which is offered in the Oh, yajna. okay, okay. Again, havan, havya. So he is the carrier ityapi vadanti. Hmm. Agni Hmm. is the carrier to reach whatever is offered to the Mhm. gods. Hmm. That is why he is Havyavahana. अस्तु अस्तु। अग्रिमश्लोकः। सप्तार्चिर्दमुना शुक्रश्चित्रभानुर्विभावसुः शुचिरपित्तमौर्वस्तु वाडवो वडवानलः। अत्र शुचिरपित्तं तावत्पर्यन्तमेव अग्नेः नामानि। So the Aurva, Vadava, Vadavanala, they will be covered in the next session. अस्तु। Now sandhiः अस्ति, पदच्छेदः सन्धिः। सप्तार्चीः दमुनाः शुक्रः चित्रभानुः विभावशुः शुचिः अपित्तं न अपितमा और अपितमौः अपित्तम् अपित्तमौः अपितमौः न अपित्तमेव। अपित्तम् ओ ओ ओ वस्तु पित्तमेव देन और वस्तु और वस्तु और वस्तु और वस्तु और्वः और्वः तु ओके ओके। वाडवः वडवानलः वाडवः वडवानलः आमाम्। सन्धिः सन्धिः अस्ति विसर्गस्य रेफा सप्तार्चिः दमुनाः अनन्तरं शुक्रः चित्रभानु अत्र सकार विसर्गस्य सकारादेश अनन्तरं च्युत्वसन्धि चित्रभानुः विभावसुः विसर्गस्य रेफा शुचिः अपित्तम् अत्र विसर्गस्य रेफः और वह तु अत्र विसर्गस्य सकारादेश वाडवः अत्र विसर्गस्य उकारादेश गुणसन्धि। अत्र सप्तार्चिः तत्र सकारान्तपुल्लिङ्गः सप्त अर्ची गुणसन्धि कुत्र महोदय? गुणसन्धि कुत्र महोदय? वाडवो फर्स्ट विसर्गम it's ukaradeshah and then because of the okay then it becomes becomes o सम्यक्। अत्र सप्तार्चिस् इति सकारान्तपुल्लिङ्गः सप्त अर्चींषि यस्य तत्र अग्नेः एतत्
when that fire it Erupts. There are erupts, or flames. there is such a big flame. There, seven sapta vanhehe jihvaha, 7 tongues, they say. Kali, Karali, Manojava, Sulohita, Sudhumravarna, Spulingini, Vishwadasakhyaha, Sapta vanhehe jihvaha. See, Vishnu Sahasraname api Saptarjita, I forget the. Isn't it the phrase there? Now suddenly I forget now. Saptar. The same thing. Saptarti, it comes in Vishnu Sahasranam also. Oh. Yeah, I don't don't know. get I have it to say now. the whole thing for me to remember. So these Vahanaha, are the 7 tongues flames, of yeah. Agni. Kali, Karali, Manojava, Sulohita, Sudhumravarna, Spulingini, Vishwadasakhya. तत्र रघुवंशे एकं श्लोकम् आगच्छति. सप्तसामोपगीतं त्वां सप्तार्णवजलेशयं सप्तार्चिर्मुनिमाचख्युः सप्तलोकैकसंश्रयम्. तत्र सप्तार्चिः इत्युक्ते पावके अग्नौ पुंसि क्रूरचक्षुषी तु त्रिषु इति मेदिनी ग्रन्थः वदति. Krurachakshushi. Oh, that means with the Kodura. कठोर. Like, because it burns everything. छायासुतः असितः सौरिः सप्तार्ची रेवती भवः. छायासुतः इत्युक्ते Chayayaha sutaha. Chaya is Surya's wife. No? So Agni is considered Surya's son in a way. I don't know. न एवं नास्ति. तत्र छायासुता is also called Saptarchi. Oh, okay. Chayasuta is also called. Oh. Is Shani Chaya's son? Shanishwara? Yes. Yeah, I think so, yeah. He is also considered as Saptarchi. Okay. Agre? That's why they say 7 years of Sunnis. Yes. He 7.5. no? 7.5, whatever they call. दमुनाः तत्रापि सकारान्त पुल्लिङ्गः. तत्र दमुनस् इत्यपि भवति, दमूनस् इत्यपि रूपमस्ति, रूपद्वयम्. दाम्यति, ग्लापयति, शमयति दमुनाः. दमु उपशमे दिवादिगणीय धातुः परस्मैपदी अस्ति. तत्र दम ऊनसि पृषोदरत्वात् वा इति ह्रस्वः इत्युक्ते दमु अपि भवति, दमू इत्यपि भवति. दमुनस् दमूनस् इति. दमेरुनसिः तत्र उणादिसूत्रमस्ति उनसिः इति. द्वयोः पदस्य प्रथमा विभक्ति दमुनः एव अस्ति. ओके. प्रथमायाः ह्रस्व इकारः अस्ति. किं? दमुनाः अत्र तु ह्रस्व उकारः अस्ति. सो प्रथमा विभक्त्यां सर्वदा दमुनसौ इति आगच्छति वा? प्रातिपदिकं तु द्वे अस्ति. प्रथमा विभक्त्याम् अपि द्वौ रूपम् अस्ति वा? एकं न एवं प्रायः नास्ति. ओके.
Usually, if the second Swarupam is within, inside the Padam, it doesn't happen. They will have right? some they will have some sutram sutra to explain the mu plus mu. They will have some sutram to make it lopa. So very tricky. अस्तु शुक्रः तत्र शोचयति शत्रून् इति शुक्रः इति एकम् अर्थं दीयते तत्र शुचशोके भ्वादिगणीय धातुः परस्मैपदी अस्ति शुचं राति इति तत्र रादाने अदादिगणीय धातुः शुक्रं रुद्ररेतः अत्र अस्ति इति अर्ष आदिभ्यः अच् इति सूत्रमस्ति तत्र अच् इति प्रत्ययः मतुबर्थे आगच्छति शुक्लः अस्य अस्ति शुक्लः पटः एवम् एतादृशरीत्या महोदय अहं न अवगतं कोऽपि न अवगतं शुचं शोके अत्र शत्रून् शोचयति इत्युक्ते शत्रून् he makes the enemies sad or feel pain like that शत्रून् शोचयति मतलब he hurts the shatrus. He hurts the shatrus. He hurt. Oh, in the war they use fire. Because he is Agni, no? He burns. He burns. Okay. Shatrus are friends. It doesn't matter. That's why I'm wondering, like, why same treatment to everybody. Yeah. Why No, but I think what they're saying is in a metaphorical or allegorical sense. Like all the gods, Shatrun, they hurt Shatrus and not you. We are not all equivalents of Sita, to get into the fire and come out as a flower. But Sucham ratiti va. So atra किमर्थं सुचं रातीति तत्रापि तत्र he gives pain इत्येव राति इत्यर्थे रादाने इति धातुः अस्ति किल ओके रादाने okay so okay dane is to give, right? Okay, the one who gives dukham in danam, that's what it's like that. Oh, you check in that Ashtadhyayi radane, what does it mean? Okay, we should look. Dane ityukte gives only. Okay. No, what radane, what does it imply according to Ashtadhyayi? Radane to give, to grant. Then maybe he gives some boons or something like that. It should be. तत्र रुज्रेन्द्राग्रवज्र विप्रकुव्रचु वृक्षुरखुर भद्रोग्र भेर भेल शुक्र शुक्ल गौरवं रेरामालाः इति उणादिसूत्रमस्ति तत्र रन् इति प्रत्ययः आगच्छति शुक्रः स्यात् भार्गवे ज्येष्ठमासे वैश्वानरे पुमान् इति मेदिनीग्रन्थः वदति शुक्रस्तु शुक्ले ज्येष्ठमासे अग्निकाव्ययोः शुक्रं तु रेतोक्षिरुजोः इति हेमचन्द्रः वदति रेतः अक्षिरुजः हेम Matup किमर्थं महोदय the previous one अर्षादिभ्यश्च तत्र अस्य तदस्ति इत्यर्थे
So with matup, what is the original word with which it will apply matup? तत्र Matup is like, see, tasya the gunaha asti. See, I think the matup, the ach affix gives the sense of the matup sense, meaning possession of that quality. Guna. Like a gunavan, shilavan, or dhairyavan, etc. The ach gives the same sense. I mean, that's what it's written there. इत्युक्ते तत्र शुक्रः इत्युक्ते शुक्लः अपि भवति किल तादृश अर्थे. So when that shuklatva is there, then it applies. Arsha adibhyah ach iti. Instead of matup, here ach pratyaya is being used. I didn't understand this, Mahodaya. अत्र किं भवति शुक्रः इत्यस्ति किल अन्तिम वाक्यं पश्यतु अत्र शुक्रधातुः शुक्ले इति दत्तमस्ति किल ज्येष्ठमासे अग्निकाव्ययोः इति दत्तमस्ति तत्र शुक्लः इति शुक्रः इत्युक्ते शुक्लवर्णः इत्यपि स्वीकर्तुं शक्यते. Okay, Sukla is Sukra Anya Artha. If you take it as Shuklaha, then that guna is there. Shukla guna is there. Ataha atra kim bhavati Shuklaha asmin asti iti arsha adibhyah ach iti sutram agachati. Tatra ach iti. Instead of matu, ach pratyaya will come. Okay, but that has no relevance with Sukra, right? They are different meanings altogether. That is there, but everywhere we have added that also, no? It has other meanings and. Shukla is actually white, right? White, Yeah, so maybe he's considered as a white. I mean he's represented as being white. When is Agni white? No. Oh, I don't know. There is no impurities, it will be white. But I think like in the pictorial representation, he's represented as white. I think I have to remember how the the Navagraha thing they draw each one. I don't know. Maybe it's the vastram for him. I don't remember. There's something white about him, Chakra. I don't remember what. अस्तु चित्रभानुः अत्र चित्राः इत्युक्ते नानावर्णाः भानवः इत्युक्ते रश्मयः यस्य he has many colored rays रश्मि सः चित्रभानुः तत्र क्षुभ्नादिषु च इति सूत्रम् अस्ति तत् किं वदति तत्र तत्तु द्रष्टव्यं क्षुभ्नादिषु च that also is something like this matup only. Agnau Surye Chitrakavrikshe Arkavrikshe iti Medini Granthaha vadati. Tatra Agnehe nama api Chitrabhanuhu Suryasya nama Chitrakavrikshaha asti Tasyapi Chitrabhanuhu iti nama asti Arkavrikshasyaapi Chitrabhanuhu iti nama. भैरवे इति शब्दरत्नाकरः वदति भैरवः तदनन्तरं तत्र अग्नौ पुच्छैः शिरोभिश्च भृशं चित्रभानुं प्रपेदिरे इति महाभारते सर्पसत्रे तत्र आगच्छति पुच्छैः शिरोभिः च भृशं चित्रभानुं प्रपेदिरे इति अग्नेः विषयं तत्र So it is like tail and head of what? Okay, it has a tail and a head. That's what it says. Bhrisham ityukte immediate, something like that. Immediate.
पुच्छैः शिरोभिश्च भृशं चित्रभानुं प्रपेदिरे. Bhairava is a deva, huh? Huh? Bhairava. Bhairave, भैरव Bhairavaha. ईश्वरस्य उग्रस्वरूपम्. Oh, चित्रभानुः पुमान् वैश्वानरे चाहस्करेऽपि च. अहस्करः इत्युक्ते सूर्यः एव. चित्रभानुः पुमान् पुल्लिङ्गे, वैश्वानरे इत्युक्ते अग्नौ, च अहस्करे सूर्ये इति. विभावसुः. अहस्करः or अहस्करे? अहः करोति इति अहस्करः. ओके. विभावसुः. तत्र विभा इत्युक्ते प्रभा एव वसु. वसु इत्युक्ते ऐश्वर्यं. वसुदेवः वदामः. ऐश्वर्य समृद्धिः. विभा प्रभा वसुधनं यस्य इति. तत्रापि पुनः सूर्ये अर्कवृक्षे वह्नौ चित्रकवृक्षे इति अमरः. सो चन्द्रे हारभेदे इति हेमचन्द्रः. चन्द्रस्य विषये अपि विभावसुः इति वदन्ति. विभा इत्युक्ते किं महोदय? विभा इत्युक्ते प्रभा. ओ प्रभा. विभा अपि दत्तं, प्रभा अपि दत्तं. तदेव. शुचिः. अत्र शुचिं पवित्रं करोति, शुचयति. तत्र हेतुमति च इति सूत्रमस्ति. दिस् इस् क्वैट् इण्ट्रेस्टिङ्ग्. द अफिक्स् णिच् आगच्छति तत्र. कटं कारयति, ओदनं पाचयति इति. तत्र किं भवति इत्युक्ते तत्र कासिटिव् वर्ब्स् इति वदामः किल. तादृश अर्थे णिच् प्रत्ययः. तत्र वार्तिकमस्ति. तत् करोति तदाचष्टे इति. तत्र किं करोति इत्युक्ते आचष्टे इति. तत्र he does that after the word सूत्रं करोति, सूत्रयति. Here कटं कारयति इति कारणवाचकः. अत्र सूत्रम्, अत्र सत्रं नास्ति, सूत्रं. सूत्रं करोति, सूत्रयति इति. He only does, but सूत्रयति. णिच् is तत् करोति तदाचष्टे इति वार्तिकेन तत्र णिच् प्रत्ययः आगच्छति. अत्र प्रसक्ति का महोदय? अत्र प्रसक्ति तत्र शुचिं करोति. सी इट् इस् बोत् वेस्. करोति शुचयति इति आगच्छति. अस्तु अस्तु, सूचयति. ओके. And this sutra has so many, some 3-4 vartikas. I have not added all those things. Only this I thought would be relevant. तत्र पुनः शुक्लवर्णः शृङ्गाररसः अपि एकः अर्थः अस्ति. शुच्य अभिषवे इति भ्वादिगणीयधातुः परस्मैपदी. शुच्यति अनेन इति. तत्र इगुपधात् कित् इति उणादिसूत्रः. तत्र इन् इति प्रत्ययः आगच्छति. ऋषिः, कृषिः, ऋषिः, शुचिः, लिपिः एतादृश. तदनन्तरम् अच इः इति तदपि उणादिसूत्रमेव. तत्रापि रविः, पविः, तरिः, कविः, अरिः, अलिः इत्यादि इत्यादि. शुचिः इति तत्र. So which one is right, or both are possible? Both are possible. Okay. प्रायः this will suit. Acha ihi. तदेव. Okay. Because the इगुपधात् कित् तत्र उपधावर्णः इ अस्ति वा?
शुचिः इत्यत्र न इक् नास्ति महोदय उपधा। अतः अचैः एव सम्यक् भवति किल? अच्छा तत्र शुचिः ग्रीष्म अग्निशृङ्गारेषु आषाढे शुद्धमन्त्रिणि ज्येष्ठे च पुंसि धवले शुद्धे अनुपहते त्रिषु। शुचिः इत्युक्ते ग्रीष्म ऋतुः अग्निः शृङ्गारेषु आषाढे आषाढमासे शुद्धमन्त्रिणि मंत्री मंत्रिणी mantra itself. मंत्री मंत्रिणी तदनन्तरं ज्येष्ठे पुंसि. So all these are pullinga shabdas. Then dhawale शुद्धे अनुपहते इति त्रिषु लिङ्गेषु धवले शुद्धे अनुपहते इति त्रिषु लिङ्गेषु भवति. What is this shloka trying to tell us? See, up to Jyeshthe it is pullinga only. So these are other meanings of Suchi. Okay. Other meanings, but they are all in pullinga. धवले शुद्धे अनुपहते तत्र त्रिषु लिङ्गेषु. So धवलः धवला धवलम्. And then शुद्धे शुद्धेः शुद्धं शुद्धः शुद्धा शुद्धम्. And then अनुपहतः. What is the last one? What does it mean? अनुपहतः. न उपहतः. उपहतः. So this mantrini, how is it pulling? मंत्रिः. This I'll check and tell you. This mantri. Then appittam. अत्र नपुंसकलिङ्गशब्दम् अस्ति. अपां पित्तम् इव दाहकत्वात्. दाहकत्वात्. Oh. It makes you thirsty. Is that what it is? Because it burns. Okay. Burns. Pittam. So like an Ayurveda. सृग्जिह्वो मंत्रजिह्वश्च त्रिधामा वातसारथिः स्वाहाप्रियः कृष्णगतिः हव्यवाढव्यसूदनः धूमध्वजः हुतवहः पाञ्चजन्यः वृषाकपिः इति. तत्र स्वाहाप्रियः इत्युक्ते अग्नेः पत्नी स्वाहा, अतः स्वाहाप्रियः. सृग् जिह्वः. Sruk is that which is offered in yajnas. So he is there to take that. Mantra jihvaha. With mantra. He also carries the mantras. Yeah. Tridhama. In all the worlds. Vatasaratihi. Vata is wind, right? Vatasaratihi. Vatasaratihi. It makes kind of sense. Okay. And Swaha Priya. Swaha Priya. Krishna Gatihi. Krishna Gatihi. Makes everything black, or the way when he goes into
तत्र will you say Krishnagatihi is that path becomes dark, no? When Agni is burning. Or the path it takes. I thought the path it takes becomes black. I thought. Havyavad. Havyavahah. Vahah. Havyasudanah. Sudanah. ओहो विचित्र सन्धि अस्ति Dhumadhvajah. So Dhuma is smoke. Smoke That is is flag. that is a pretty word. Dhumadhvajah. Should use it somewhere. Hutavahah. Yeah. Panchajanyah Vrishakapihi. Vrishakapiramayatma. Panchajanya. It is another Panchajanya is Krishna's Shankam. Krishna's Shankha. But I guess it also has the same name. Okay. So Panchajanya is also called a Pittam. That's what it is. Vrishakapihi is what? Vrishakapihi. This also I had to check. Actually, I forgot what it is. I found it very interesting. So that also comes in Vishnu Sahasranama, Vrishakapihi. Vrishakapi actually means sun also, fire also. Okay. Yeah. I don't know why, but it says so. Also, it says man ape. Man ape? Ape. Kapihi. Kapihi, like a monkey? Am. अत्र अपां पित्तम् up is water, no? Water. Okay. Dahakatvat. पित्तम् इत्युक्ते? पित्तम् इत्युक्ते acid, acidic, something like that. So what happens? There is this Vadavaha. So there is a fire in Samudram also, no? Something related to that. अस्तु अत्र और्वः एतत् सर्वम् अग्रिमकक्ष्यायां भविष्यति Mahodaya, I forget the difference between one is wind, Analaha is Agni, which is which now I forget. Anila is wind, no? Yeah. Anila is wind. Oh, okay. So Analaha is fire. Yeah, I don't forget because that's my name. I know. That's why I was going to ask you. Okay. अस्तु तत्र वृषाकपिः इत्युक्ते तत्र बहूनि अर्थानि सन्ति विष्णुः इन्द्रः The Vishnu, that's why it's in Vishnu Sahasranamam. That's all I remember. Kapirame Atma. I have to start from the beginning. Only then I remember. महोदय गतकक्षायाः एकः शब्दः अस्ति तनुनपात्. सो तत्र प्रातिपदिकं समाने एव तनुनपात् एव. तनूनपात् इति वा? There was a previous sloka there.
कृपटयोनि चलनो जाते हाँ, वेदास्तनून् पात्। तनूनपात् हाँ। प्रश्नः तो कः? तत्र प्रातिपदिकं प्रथमाया द्वयोः समानेव। हाँ, ओके। अस्तु समापयामः वा? आम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। अद्य